नमस्काराः विद्वांसः। ह्यः व्याकरणपाठे अस्माभिः अनिटां धातूनां परिगणनप्रसंगे ये अजन्ताः धातवः सन्ति तेषु ये न्यूनसंख्यायां सेटः धातवो वर्तन्ते तेषां परिगणनं कृतं। संग्रहकारिका उक्ता, कारिकायाश्च व्याख्यानं विहितम्। ऊदृढिदन्तैर्योति रूक्ष्णो शीं श्नु नु क्षु श्वेडिं श्रीभिः ब्रिंग व्रियभ्यां च विनयिकाचो जन्तेषु निहताः स्मृताः। अजन्तेषु धातुषु एभ्यः परिगणितेभ्यः धातुभ्यः अन्ये ये धातवः ते सन्ति अनुदात्ताः, अतएव अनिट्काः। ये च परिगणिताः सन्ति श्लोके ते सेट्काः सन्ति। ऊदन्ताः सर्वे शेटकाः सन्ति, ऋडीदन्ताः सर्वे शेटकाः सन्ति। ह्रस्वोकारान्तेषु षट् सन्ति शेटकाः, यु रु क्ष्णु श्नु नु क्षु इति एते। ईकारान्तेषु द्वौ धातु शेटकौ वर्तेते, तौ च स्तः कौ शीं डीं ईकारान्तेषु। ऋकारान्तेषु द्वौ धातु शेटकौ वर्तेते, तौ स्तः ब्रिंग ब्रिय। एवं ह्रस्वेकारान्तेषु अपि द्वौ धातु शेटकौ वर्तेते, तौ च धातु स्तः कौ श्वे श्री इत्येतत्। अन्ये सर्वेपि अजन्ताः धातवः अनिट्काः सन्ति। आकारान्ताः सर्वे अनिट्काः, ह्रस्वेकारान्ताः द्वौ विहाय सर्वे अनिट्काः, दीर्घेकारान्ताः द्वौ विहाय सर्वे अनिट्काः। ह्रस्वोकारान्तेषु षट् विहाय सर्वे अनिट्काः, दीर्घोकारान्ताः सर्वेपि सेट्काः। ह्रस्वरिकारान्तेषु ब्रिंग ब्रिय इति द्वौ सेट्कौ अन्ये सर्वे अनिट्काः। दीर्घ ऋकारान्ताः सर्वेपि सेट्काः एव सन्ति। एवं च ये जन्ताः सन्ति ते आदि च उपदेशेषिति इति सूत्रेण अशित् प्रत्यय विषये आत्वविधानात् आकारान्ताः भवन्ति, अतः अनिट्काः एव सन्ति। यथा पा धातुः अनिट् अस्ति सेट् वा अस्ति, अस्माभिः ज्ञातुं शक्यते। पा धातुः कीदृशः अस्ति? अनिट् अस्ति, यतोहि परिगणितेषु नास्ति। ची धातुः अनिट् अस्ति सेट् वा अस्ति? अनिट् अस्ति, यतोहि परिगणितेषु नास्ति। डुक्री द्रव्य विनिमय क्री धातुः अनिट् अस्ति सेट् वा अस्ति? अनिट् अस्ति। हरणे ह्री धातुः अनिट् अस्ति सेट् वा अस्ति? अनिट् अस्ति। एवं अस्माभिः ज्ञातुं शक्यते। इदानीं हलन्तेषु धातुषु ये धातवः अनुदात्ताः सन्ति तेषां संख्या न्यूना वर्तते। अनुदात्त भिन्नानां धातूनां सेट्कानां संख्या भूयसी वर्तते। अतः तेषु अनुदात्तानां धातूनां परिगणनं क्रियते। तेषां संग्रह श्लोकाः सन्ति। तेषु प्रथमा कारिका विद्यते। शक्लृ पच् मुच् रिच् वच् विच् सिच् प्रच्छि त्यज निजिर् भयः। भंज भुज भ्रश्च मस्जि यज युज रुज रंज
विजिर स्वंजि संज सृजः। हलन्तेषु प्रथमं कवर्गीयान्तानां धातूनां परिगणनं विधेयम्। कवर्गे प्रथमः वर्णः अस्ति ककारः, अतः ककारान्तेषु के धातवः सन्ति अनुदात्ताः इति चिन्तायाम् उच्यते शक् लृ एकः। ककारान्तेषु एकः लृदित् शक् धातुः एव अनुदात्तो वर्तते। शक् धातुः लृदित् भिन्नः अन्यः अपि वर्तते। लृदित् पाठेन तस्य परिगणनम् अत्र नास्ति इति एकः पक्षः अस्ति। शक्लि इति लृदित् धातुः अस्ति स्वादिगणे। शक्लि शक्तौ तस्य रूपं भवति शक्नोति, तस्य अत्र ग्रहणम् अस्ति। अन्यः लृदित् भिन्नः शक् धातुः अस्ति दिवादौ शक विभाषितो मर्षणे, तत्र विभाषितः इत्यस्य अर्थः उभयपदी, परस्मैपदी अपि अस्ति आत्मनेपदी अपि अस्ति। शक्यति शक्यते इति उभयत्र रूपं तस्य भवति। एतत् पाठानुसारं तस्य अनिट् सुग्रहणं नास्ति, परन्तु स्वयं कौमुदी कृता तत्र शक् धातोः लुटि लृटि यत् रूपं दर्शितं तत्र इटः अभावः दर्शितः। लुटि शक्ता, लृटि शक्ष्यति शक्ष्यते इति रूपं दत्तम् उदाहरण स्वरूपेण। अतः तेन उदाहरणदानेन ज्ञायते यत्र एतद् विषये मतभेदो वर्तते। भाष्यकार मतानुसारं शक धातुः यः दैवादिकः सः सेटकः वर्तते, किन्तु एतदनुसारम् एतत् पाठानुसारं सेटकः वर्तते, किन्तु भाष्यमतानुसारम् अनिटकः एव वर्तते। तदनुसारम् एव कौमुदी कृता तत्र दिवादि प्रकरणे शक्ता शक्ष्यति इति उदाहरणं दत्तम् अस्ति। किन्तु तत्र आचार्येण भट्टोजी दीक्षितेन एतदपि लिखितं यत् अयं धातुः षेटकः इति एके एके एतत् कारिका मतानुसारेण। अन्ये आचार्याः वदन्ति यत् यह धातुः लृदित् नास्ति स अनिट् नास्ति अपितु षेट् अस्ति, अतः इडागम सहितं तस्य रूपं ज्ञातव्यम् इति तत्रैव आचार्येण उल्लिखितं वर्तते। अतः मतभेदेन लृदित् धातुः अनिट् अलृदित् धातुः सेट् इति एकं मतम्, किंच उभौ अपि धातु लृदित् अपि लृदित् भिन्नोपि अनिट् एव इति अन्यत् मतम् भवतु। तर्हि ककारान्तेषु एकः एव धातुः अनिट् वर्तते, अन्ये सर्वेपि ककारान्ताः धातवः षेटः वर्तन्ते। कवर्गीयान्तेषु खकारान्ताः गकारान्ताः घकारान्ताः धातवः ये सन्ति ते सर्वेपि षेटः एव सन्ति, तेषु कोऽपि धातुः अनिट् नास्ति, अनुदात्तो नास्ति। एवं च कवर्गीयान्तानां ग्रहणं जातम्। अग्रे चवर्गीयान्तेषु प्रथमः वर्णः चकारः, चकारान्तानां विषये वक्तव्यम्। चकारान्तेषु धातुषु एते धातवः सन्ति अनुदात्ताः अनिटः। के? पच, मुच, रिच, वच, विच, सिच। कति धातवः सन्ति? षट्। एते षट् धातवः सन्ति अनुदात्ताः अर्थात अनिटः। अन्ये
एतद् व्यतिरिक्ताः अन्ये सर्वेपि चकारान्ताः धातवः सेटः सन्ति। तदनन्तरं छकारः भवति च छ, छकारान्तेषु प्रच्छ इति एक एव धातुः अनुदात्तः अस्ति। अन्ये सर्वे छकारान्ताः सेटः वर्तन्ते। चकारानन्तरं जकारान्तस्य विषये वक्तव्यं। जकारान्तेषु धातुषु एते धातवः सन्ति अनुदात्ताः के त्यज निजिर भजः। समासं कृत्वा पदं दर्शितम् अस्ति। त्यज च निजिर च भज च इति त्यज निजिर भजः। त्यज धातुः निजिर, निजिर धातुः इरित् वर्तते। निजिर धातुः भज धातुः। किंच भंज भुज भ्रश्ज मश्ज यज युज रुज रंज विजिर अयमपि इरित् वर्तते। स्वंजी संज सृजः एते सर्वे धातवः अनुदात्ताः सन्ति जकारान्तेषु। एते कति सन्ति? 15। जकारान्तेषु 15 अनुदात्ताः सन्ति। अन्ये सर्वे अनुदात्त भिन्नाः उदात्ताः सन्ति, सेटः सन्ति। तदनन्तरं झकारान्तेषु कोऽपि अनुदात्तो नास्ति। चवर्गानन्तरम् अस्ति भवति टवर्गः। टवर्गान्तेषु कोऽपि धातुः अनुदात्तो नास्ति, सर्वे सेटः एव वर्तन्ते। टवर्गानन्तरं तवर्गः आगच्छति। तवर्गेषु प्रथमं तकारः। तकारान्तोऽपि कोऽपि धातुः अनुदात्तो नास्ति, सर्वे तकारान्ताः धातवः सेटः एव वर्तन्ते। एवं थकारान्ताः अपि सर्वे सेटः एव वर्तन्ते। दकारान्तेषु ये धातवः अनुदात्ताः सन्ति तेषां परिगणनं क्रियते। अद क्षुद खिद छिद तुदिनुदः एकं पदमिदं वर्तते समासेन। पद्य भिद विद्यतिर्विनद शद शदी स्विद्यतिः स्कन्दी हदी एते दकारान्ताः धातवः अनुदात्ताः सन्ति। कति सन्ति एते? संख्यायां 15। जकारान्ताः अपि 15, दकारान्ताः अपि 15 सन्ति। अत्र यत्र यत्र समासः अस्ति तद् ज्ञातव्यम्। अद क्षुद खिद छिद तुदिनुदः इति समस्तम् एकं पदं वर्तते। अतएव प्रथमा बहुवचनान्तं। पद्य भिद अनयोः समासः समाहारत्वात् एकवचनम् अस्ति। विद्यतिर्विनद अत्रापि द्वयोः समाहारः समाहारद्वन्द्वसमासः, अतएव एकवचनं वर्तते। शद शदी अत्र इतरेतरयोगद्वन्द्वः, अतएव द्विवचनं वर्तते। खिद्यतिः असमस्तम् इदं पदम् एकवचनान्तं। स्कन्दी हदी इतरेतरयोगद्वन्द्वः, अतएव द्विवचनं वर्तते। क्रुध इति असमस्तम्। क्षुधि बुध्यति अत्र इतरेतरयोगद्वन्द्वः। क्षुध्यतिश्च बुध्यतिश्च इति क्षुधि बुध्यति द्विवचने रूपं वर्तते। दकारान्तेषु अदादयः 15 धातवः सन्ति अनुदात्ताः, अतएव अनिट्काः। एतद्व्यतिरिक्ताः अन्ये सर्वे धातवः षेट्काः भवन्ति। दकारात् परं आगच्छति धकारः। धकारान्तेषु ये वर्ण ये धातवः अनुदात्ताः सन्ति तेषां वर्णनं क्रियते। क्षुधि बुध्यति एतौ द्वौ। अग्रे च बन्धिर् युधि रुधि राधि व्यधशुधः साधि सिद्ध्यति। अत्रापि समास ग्रहणं द्रष्टव्यं। क्षुधि बुध्यति इत्यत्र इतरेतरयोगद्वन्द्वः, अतएव द्विवचनम् इति उक्तमेव। बन्धरि इति असमस्तं पृथक् पदं। युधि रुधि अत्रापि इतरेतरयोगद्वन्द्वः, अतएव द्विवचनं। राधि व्यधशुधः अत्र
इतरेतर योग द्वंद्व त्रयाणाम अतएव बहुवचनम शादि सिद्ध्यति इतरेतर योग द्वंद्व अतएव द्विवचनम वर्तते। तो धकारांतेषु कति धातवः संजाताः? एकादश। एकादश धातवः धकारांतेषु सन्ति अनुदात्ताः। एतद् व्यतिरिक्ताः अन्ये सर्वे धकारान्ताः षेटकाः भवन्ति। धकारानन्तरम् आगच्छति तवर्गस्य अन्तिमः वर्णः नकारः। नकारान्तेषु मन्य हन् मन्यश्च हञ्च तयोः समाहारः मन्य हन् समाहार द्वन्द्वत्वात् एकवचनं वर्तते। द्वौ एव धातु अनुदात्तौ वर्तेते। एकः मन् धातुः अपरश्च हन् धातुः। मन्य इति ग्रहणेन शन विकरणः यः मन धातुः स एव अनुदात्तः। यश्च उ विकरणः स अनुदात्तो नास्ति स सेट् भवति इति ज्ञातव्यम्। अग्रे वक्ष्यति स्वयं ग्रन्थकारः। अग्रे पवर्गीयान्तेषु प्रथमः वर्णः पकारः वर्तते। अतः पकारान्ताः ये धातवः तेषु के सन्ति अनुदात्ताः इत्युच्यते। आप क्षिप क्षुपि तप तिपस् तृप्यति दृप्यति लिप लुप वप शप स्वप श्रिपि। अत्र आप क्षिप क्षुपि तप तिपः इत्यन्तम् एकं पदं प्रथमा बहुवचनान्तं सर्वेषाम् इतरेतर योग द्वन्द्व समासः वर्तते। तृप्यति दृप्यति अत्रापि इतरेतर योग द्वन्द्व अतः द्वयोः द्वन्द्वे द्विवचनं वर्तते। लिप लुप वप शप स्वप श्रिपि एतेषां धातूनाम् अग्रे यभ रभ लभ गम नम यमः इत्येतत् पर्यन्तं सर्वेषां समासः वर्तते। अतः एकं पदम् अस्ति। लिप इत्यारभ्य यमः इत्येतत् पर्यन्तं पदम् एकं वर्तते। सर्वेषां इतरेतर योग द्वन्द्वः समासः अस्ति। तर्हि पकारान्तेषु के धातवः सन्ति? आप क्षिप क्षुपि तप तिप तृप्य दृप्य एतौ द्वावपि धातु शन विकरणौ ग्राह्यौ। लिप लुप वप शप स्वप श्रिपिः एतावत् पर्यन्तं कति धातवः जाताः? त्रयोदश। त्रयोदश धातवः सन्ति धकारान्तेषु अनुदात्ताः। एतद् व्यतिरिक्ताः अन्ये सर्वे धकारान्ताः सेटो भवन्ति। अग्रे पकारानन्तरं फकारः अस्ति। फकारान्तेषु कोऽपि अनुदात्तो नास्ति। तदनन्तरं बकारः। बकारान्तेषु अपि कोऽपि अनुदात्तो नास्ति। बकारात् परं भकारः भवति। भकारान्तेषु सन्ति अनुदात्ताः के यभ रभ लभ एते त्रयः एव धातवः भकारान्तेषु अनुदात्ताः। भकारानन्तरं मकारः। मकारान्तेषु अनुदात्ताः सन्ति के गम नम यमो एतत् पर्यन्तम् एकं पदम् अस्ति इति उक्तं पूर्वं लिप् इत्यारभ्य। गम नम यमः गम धातुः नम धातुः यम धातुः रमिः रम धातुश्च एते चत्वारः धातवः मकारान्तेषु अनुदात्ताः। अन्ये सर्वे मकारान्ताः सेटकाः सन्ति। मकारानन्तरं हल्षु वर्णः आगच्छति। य र ल व यकारान्ताः रेफान्ताः लकारान्ताः वकारान्ताश्च ये धातवः सन्ति ते सर्वे सेटकाः एव सन्ति। तेषु कोऽपि अनुदात्तो नास्ति। तदनन्तरम् आगच्छति षकारः। षकारान्तेषु धातवः सन्ति अनुदात्ताः के कृषिर् दंशि दिशि दृश मृष ऋष रुष लिश विष स्पृशः एते। कृषिर् इति पृथक् पदम् दंशि दिशि अनयोः द्वन्द्वः अत एव द्विवचनम्। दृश मृष ऋष रुष लिश विष स्पृशः सर्वेषां
इतरेतर योगद्वन्द्वः अतएव बहुवचनं वर्तते। शकारान्तेषु कति धातवः सन्ति? 10 10 धातवः अनुदात्ताः सन्ति, अन्ये सर्वे सेट्काः सन्ति। तदनन्तरं मूर्धन्यः शकारः। शकारान्तेषु कृषिः त्विष तुष द्विष दुष पुष्य पिष विष शिष श्लुष शुष श्लिष्यतयो श्लिष्यतयः एतावत् पर्यन्तं समस्तम् एकं पदं वर्तते। कृषिः इति पृथक् पदं, कृषिः कृष् धातुः, तदग्रे त्विष इत्यारभ्य श्लिष्यतयः इत्येतत् पर्यन्तं समस्तम् एकं पदं वर्तते, अतएव प्रथमा बहुवचनान्तम् अस्ति। तर्हि कृष त्विष तुष द्विष दुष पुष्य पिष विष शिष शुष श्लिष शन्व्य कर्णः श्लिष धातु श्लिष्य इत्यनेन कति धातवः जाता है? 11। शकारान्तेषु 11 अनुदात्ताः अनिताः सन्ति, अन्ये सर्वेपि शेटः एव वर्तन्ते। तदनन्तरं सकारः आगच्छति। सकारान्तेषु घसिः वसतिः। घस धातुः एकः, वसतिः इत्यनेन शप विकर्णः वस धातुः। एतौ द्वौ एव धातु अनुदात्तौ वर्तेते, अन्ये सर्वे सकारान्ताः सेट्काः सन्ति। सकारानन्तरं हकारः। हकारान्तेषु के धातवः सन्ति अनुदात्ताः इत्युच्यते। दह दिहि दुहो नः मिह रुह लिह वहिस्तथा। दह दिहि दुहो दुहः इति एकं समस्तं पदम्, इतरेतर योगद्वन्द्वः, अतएव प्रथमा बहुवचनं वर्तते। नः मिह रुह लिह इति समस्तम् एकं पदं, समाहारद्वन्द्वः, अतएव एकवचनं वर्तते। वही इति पृथक् पदं वर्तते। अतः हकारान्तेषु के धातवः सन्ति अनुदात्ताः? दह दिह दुह नः मिह रुह लिह वह। कति धातवः सञ्जाताः? 8 8 धातवः अनुदात्ताः, अन्ये सर्वे हकारान्ताः सेट्काः सन्ति। एवं च हलन्तेषु सर्वेषाम् अनुदात्तानां धातूनां संग्रहः सञ्जातः, परिगणनं सञ्जातम्। आहत्य कति धातवः अनुदात्ताः सञ्जाताः हलन्तेषु इत्युच्यते। अनुदात्ता हलन्तेषु धातवो द्व्यधिकं शतम्। द्व्यधिकं शतम्, शतं किञ्च द्वौ, द्व्युत्तरं शतं धातवः संख्यायाम् अनुदात्ताः सन्ति। एते हलन्तेषु एव सन्ति। अजन्तेषु तु परिगणित भिन्नाः सर्वे धातवः अनुदात्ताः सन्ति। हलन्तेषु द्व्यधिकं शतं धातवः अनुदात्ताः सन्ति, अन्ये सर्वेपि धातवः अनुदात्त भिन्नाः षट्काः वर्तन्ते इति परिगणनं सञ्जातम्। एतेषु परिगणितेषु धातुषु कुत्रचित् कस्मिंश्चित् धातौ कस्यचित् विकरणस्य पाठः कृतः वर्तते। सः किमर्थः इति तम् अर्थं बोधयति ग्रन्थकारः। तुदादौ मतभेदेन स्थितौ यौ च चुरादिषु त्रिप् द्रिपि तौ वारयितुं श्यना निर्देश आदृतः। त्रिप द्रिप धात्वोः श्यन् सहितः पाठः कृतः वर्तते। त्रिप्यति द्रिप्यति इति पाठः अस्ति। त्रिप धातोः अग्रे अपि श्यनः निर्देशः, द्रिप धातोः अग्रेपि श्यनः निर्देशः अस्ति। स किमर्थः अस्ति इति चेत् उच्यते। त्रिप द्रिपि इमौ धातु मतभेदेन तुदादौ स्थितौ स्तः। मतभेदेन स्थितौ स्तः। केषाञ्चित् आचार्याणां मते एतौ धातु तुदादौ वर्तेते। किंच चुरादिषु अपि इमौ धातु स्तः। तेषां ग्रहणं मा भूत्। तुदादौ स्थितयोः
चुरादौ च स्थितयोः त्रिप द्रिप इत्यनयोः धात्वोः ग्रहणम् अत्र मा भूत इत्यर्थम् अनिटकारिकासु शन विकरण विशिष्टयोः ग्रहणं कृतं वर्तते। तृप्यति दृप्यति इत्यनेन एतेन किम् आयातम् शन विकरणः यः त्रिप धातुः दृप धातुश्च अस्ति स एव अनुदात्तः अस्ति। यश्च अन्यस्मिन् गणे पठितः तुदादौ गणे पठितः अथवा चुरादौ गणे पठितः अस्ति स त्रिप धातुः दृप धातुर्वा अनुदात्तो नास्ति। तुदादि गणे पठितौ चुरादि गणे पठितौ च इमौ धातु षेट्कौ एव स्तः। केवलं दिवादि गणे पठितौ इमौ धातु अनिटकौ वर्तेते इति सूचनाय तृप्यति दृप्यति इति शन विकरण विशिष्टस्य ग्रहणं कृतं वर्तते। अर्थ अवगतः। तुदादौ मतभेदेन स्थितौ यौ च चुरादिषु त्रिपद्रिपि तौ वारयितुम् अनुदात्तेषु तेषां ग्रहणं नास्ति इति दर्शयितुं शन निर्देश आदृतः। शन विकरणेन निर्देशः कृतः वर्तते। किंच स्विद्य पद्यौ सिद्ध्य बुद्ध्यौ मन्य पुष्य श्लिषः शना एवमेव स्विद्य इत्यत्रापि स्विद धातोः अग्रे शन निर्देशः अस्ति। पद्य पद धातोः अग्रे शनः निर्देशः अस्ति। सिद्ध्य बुद्ध्यौ सिद्ध धातोः बुध धातोश्च अग्रे शन विकरणं निर्दिष्टम् अस्ति। मन्य इत्यत्र मन धातोः अग्रे शन विकरणः अस्ति। पुष्य पुष धातोः अग्रे शन विकरण पाठः वर्तते। श्लिष्य श्लिष्यतयः इति पाठः अस्ति। श्लिष् धातोः अग्रेपि शन विकरणस्य पाठः वर्तते। सोऽपि पाठः एतदर्थ एव यत् दिवादिगण पठितानाम् एव एतेषां शन विकरणानां धातूनाम् अनुदात्तेषु ग्रहणं कर्तव्यम्। ये च धातवः एतेषु यः कोऽपि धातुः अन्येषु गणेषु पठितः वर्तते तस्य अनुदात्त मध्ये ग्रहणं नास्ति इति बोधयितुम् एतेषु सर्वेषु धातुषु शनः निर्देशः कृतो वर्तते। तेन दिवादिगण पठितः स्विद् धातुः दिवादिगण पठितः एव पद धातुः दिवादिगण पठितः एव सिद्ध बुध इमौ धातु दिवादिगण पठितः एव मन धातुः पुष धातुः श्लिष् धातुश्च अनुदात्ताः सन्ति नान्यगण पठिताः अनुदात्ताः भवन्ति इति ज्ञातव्यम्। एवं वसिः शपा वश धातोः अग्रे शपः निर्देशः कृतो वर्तते। वसति इति प्रयोगः अस्ति। तेन भ्वादिगण पठितः यः वस धातुः स एव अनुदात्तः अन्यगण पठितः अनुदात्तो नास्ति। लुका यौतिः यौति ऊदृडदन्तैर्यौति यौति इत्यत्र यु धातोः लुग् विकरण विशिष्टस्य ग्रहणम् अस्ति। तेन ज्ञायते अदादिगण पठितः यः यु धातुः स एव सेट अस्ति। अजन्तेषु सेटां परिगणनं वर्तते। यौतिः अर्थात अदादिगण पठितः यु धातुः सेट वर्तते। तद् भिन्नः यः यु धातुः सः अनिट् अस्ति। निर्दिष्टः यौति लुका यौतिः निर्दिष्टः। किमर्थं लुका निर्दिष्टः यौतिः त अन्य निवृत्तये अन्यगण पठितस्य तस्य धातोः सेटां धातूनां मध्ये ग्रहणं मा भूत् इत्येतदर्थम्। यु धातुः कः सेट वर्तते यः अदादिगण पठितः। यश्च गणान्तर पठितः सः सेट नास्ति अनिट अस्ति। एवमेव णिजिर् विजिर् शक्लि इति सानुबन्धा अमि तथा। णिजिर् इति इर अनुबंध सहितस्य निर्देशः। विजिर् इत्यस्यापि इर इति अनुबंध सहितस्य निर्देशः। सः निर्देशः किमर्थः यः इर
इति अनुबंध विरहितः अस्ति तस्य अनुदात्तानां मध्ये ग्रहणं नास्ति। कः अणिज धातुः कः बीज धातुः अनुदात्तः अस्ति यः इरित् अस्ति यः इरित् नास्ति तस्य अनुदात्त मध्ये ग्रहणं नास्ति। किंच शक्लृ इति उक्तमेव एतद् विषये पूर्वमेव। लृदित् यः शक धातुः स्वादिगण पठितः सः एतन् कारिका मतानुसारेण अनुदात्तः अस्ति। अयश्च दिवादिगण पठितः लृदित् भिन्नः शक धातुः शक विभाषितो मर्षते सः अनुदात्तो नास्ति सः सेट वर्तते एतन् कारिका मतानुसारम् एतत् कारिका मतानुसारम् परन्तु भाष्य मतानुसारं सः अपि अनिट वर्तते अतएव कौमुदी कृता शक विभाषितो मर्षणे इत्यस्यापि दिवादिगण पठितस्य धातोः उदाहरणं शक्ता शक्ष्यति शक्ष्यते इति दत्तमस्ति। मतद्वयम् अपि तत्र तेन बोधितम् अस्ति। इति सानुबन्धा अमी तथा अमी माने एते त्रयः धातवः निजिर बिजिर शक्लृ इति सानुबन्धाः अनुबन्ध विशिष्टाः निर्दिष्टाः किमर्थं तत्तद् अनुबन्ध विरहितानां तेषाम् अग्रहणार्थम्। विन्दतिश्चान्द्रदौर्गादेरिष्टो भाष्येऽपि दृश्यते। विद धातुः चतुर्षु गणेषु पठितः वर्तते। एकः अदादिगणे विद ज्ञाने वेत्ति। द्वितीयः दिवादिगणे विद सत्तायां विद्यते। तृतीयः श्रम विकरणः रुधादिगणे विद विचारणे विन्ते आत्मनेपदी। चतुर्थश्च विद्लृ लाभे तुदादिगणे उभयपदी वर्तते विन्दते विन्दति इति उभयं रूपं भवति। एकः चुरादिगणे अपि अस्ति तस्य तु वेदयते इति रूपं भवति। अत्र चतुर्षु विद धातुषु कः कः विद धातुः अनुदात्तः इति विचारणायां कारिकायां द्वयोः उल्लेखः कृतः वर्तते। कयोः? विद्यतिर्विनद। विद्यतिः इत्यनेन किं ज्ञायते? शन विकरणः दैवादिकः विद धातुः विद सत्तायां। विनद इत्यनेन किं ज्ञायते? श्नम विकरणः रुधादिगण पठितः विद विचारणे इति धातु। एतौ द्वौ विद धातु अनुदात्तौ वर्तेते कारिकानुसारम्। अन्यौ द्वौ कौ अदादिगण पठितः ज्ञानार्थकः विद धातुः तुदादिगण पठितश्च लाभार्थकः विद धातुः। एतौ द्वौ विद धातु अनिटौ न स्तः सेटौ एव स्तः इति कारिका मतं वर्तते। अतएव विद्यतिर्विनद इति उक्तम्। ज्ञायते अवगम्यते। चतुर्षु विद इति धातुषु द्वौ धातु अनुदात्तौ स्तः। कौ? दिवादिगण पठितः शन विकरणः एकः रुधादिगण पठितः श्नम विकरणश्च अपरः। एतौ द्वौ अनुदात्तौ अनिट्कौ। अन्यौ द्वौ अदादिगण पठितः ज्ञानार्थकः विद धातुः तुदादिगण पठितश्च लाभार्थकः विद धातुः इमौ श्रेटौ स्तः इति कारिका मतम्। तत्र मतभेदः अपि अस्ति। तन् मतभेदं दर्शयति बिन्दतिश्चान्द्रदौर्गादेः इष्टो भाष्येऽपि दृश्यते। बिन्दतिः अर्थात तुदादिगण पठितः शविकरणः विद धातुः। सः अपि
चांद्र दौर्गादेः आचार्यस्य मतेन अनुदात्त मध्ये पठितुम् इष्टः। अनुदात्त तौदादिकः अपि विदधातुः चांद्र दौर्गादेः आचार्यस्य मतेन अनुदात्तः एव अस्ति। तत्र भाष्यमतं किम् उच्यते भाष्येऽपि दृश्यते। भाष्येऽपि तस्य तौदादिक विदधातोः अनुदात्तेषु ग्रहणं दृश्यते। अतः सोऽपि धातुः तौदादिकः विद्धातुः अनुदात्तः इति मंतुं शक्यते। परन्तु व्याघ्रभूत्यादयः आचार्याः तं तौदादिकं विद्धातुम् अनुदात्तं न मन्यन्ते। अतएव आसु कारिकासु तस्य उल्लेखो नास्ति। व्याघ्रभूत्यादयस्त्वेनं नेह पेठुरिति स्थितम्। व्याघ्रभूत्यादयः आचार्याः एनं तौदादिकं विद्धातुम् इह आसु कारिकासु न पेठुः पाठं न कृतवन्तः। अतः व्याघ्रभूत्यादीनां मतेन तौदादिकः विदधातुः अनिट् वर्तते। अचान्द्र दौर्गादेः भाष्यकारस्य च मतेन सः शेट वर्तते इति यत्र यत्र मतान्तरता वर्तते सापि आचार्येण स्वयं व्याख्याता। किंच रंजी मस्जी अधिपदी नुद क्षुध शुषि पुषि शिशि भाष्यानुक्ता नवे होक्ता व्याघ्रभूत्यादि सम्मते। आसु कारिकासु पठितेषु अनुदात्त धातुषु नवधातवः सन्ति ये पठिताः सन्ति अनुदात्तेषु। परन्तु ते नवधातवः भाष्यकारादिभिः अनुदात्त मध्ये न परिगृहीताः सन्ति। तथापि व्याघ्रभूत्यादीनाम् आचार्याणां मतेन आसु कारिकासु तेषां पाठत्वात् यह पाठः प्रदर्शितः वर्तते। अतः एतेषां नवानां विषयेपि मतद्वैविध्यं जातं। भाष्यकारादि मतेन एते नवधातवः शेटकाः वर्तन्ते। व्याघ्रभूत्यादीनाम् आचार्याणां मतेन एते नवधातकाः धातवः अनिटकाः वर्तन्ते। ते नवधातवः के सन्ति? रंजि मस्जि जकारान्तेषु द्वौ रंज मस्ज, अधिपदी दकारान्तेषु द्वौ अद पद, नुद इति त्रयः दकारान्तेषु त्रयः, अधिपदी इति समस्तं पदं, नुद इति पृथक् पदम्। तुद वर्तते अत्र तु नुद इति पाठः वर्तते। पाठ पाठ कस्मिंश्चित् ग्रन्थे तुद इति पाठः, कस्मिंश्चित् ग्रन्थे नुद इति पाठः भवतु। नुद वा तुद वा। धकारान्तेषु एकः क्षुध, षकारान्तेषु त्रयः शुषि पुषि शिशिः, शुष पुष शिश। एते नवधातवः आहत्य सन्ति ये भाष्यकारादिभिः अनुदात्तेषु न परिगणिताः सन्ति। भाष्यानुक्ताः भाष्ये अनुदात्तत्वेन अनुक्ताः सन्ति। तथापि न व इह उक्ताः, इह आसु कारिकासु अनुदात्तत्वेन उक्ताः सन्ति। यतो हि तत्र व्याघ्रभूत्यादीनाम् आचार्याणां सम्मतिः अस्ति। एवं प्रकारेण सर्वेषाम् अनुदात्तानां धातूनां संग्रहः संजातः। एताः कारिकाः स्मृत्वा वयं सुकरतया ज्ञातुं प्रभवामः यत् कः धातुः अनिट् वर्तते, कश्च धातुः सेट् वर्तते। यदा कश्चित् पृच्छेत् किं भो सु इति धातुः अनिट् अस्ति सेट् वा अस्ति, तर्हि अस्माभिः वक्तुं शक्यते ऊदन्तः अस्ति अतः सेट् वर्तते। नी णीय प्रापणे नी इति धातुः अनिट् अस्ति सेट् वा अस्ति, तर्हि वक्तुं शक्यते इकारान्तेषु तु द्वौ एव धातु शेटौ वर्तेते। कौ डिङ् शिङ् तद् भिन्नः नी इति अनिट् वर्तते। एवं च सर्वेषां धातूनां विषये अनिट् वा
सेट वा इति शंका निवारिता भवति। वयं निःशंका संजाताः स्मः। अद्य पाठस्य अत्रैव विरामो विधीयते। अग्रे स्पर्धधातोः रूपाणि अस्माभिः वक्ष्यन्ते। ओम शांति शांति।